శ్రీ శివా అష్టోత్తర శతనామ స్తోత్రం వినిపిస్తున్నవారు బాళసుబ్రమణ్యం కలవలపల్లి శివో మహేశ్వరూపా శంకరూల विष्णुवल्लभः सिपिविष्टः अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वः त्रिलोकेशः सितिकण्ठः शिवाप्रियः उग्रह कपाले कामि अंधकासुरसूदन गंगाधरो लटाक्ष काल कालकृपानि भीम परशुहत मृगपाणी जटाधर कैलासवासी कवचिः कठोरः त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोत्थूलितविग्रहः सामप्रियः स्वरमयः त्रयीमूर्तिः अनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः अविः यज्ञमयः सोमः पञ्चवक्त्र शिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्दर्शो गिरीशो गिरिसो अनघः भुजङ्गभूषणो भर्गो गिरिधन्वी गिरिप्रियः वृत्तिवाति भगवान्मदिप मृत्युंजय सूक्ष्मतु जगद्यापी जगद्गु योम केशो चारु चारुविक्रम रुद्रो भूतपतिः स्थाणुः अहिर्बुध्यो दिगम्बरः <coughs> अष्टमूर्ति अनेकात्मा सात्विकः शुद्धविग्रहः शश्वतः खण्डपरशुः अजः पाशविमोचकः मृडः पशुपतिः देवो महादेवोऽव्ययो हरिः पोषदन्तभित् अव्यग्रो दक्षाधरहरो हरः <coughs> भगनेत्रभित् अव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदो अनन्तः तारकः परमेश्वरः एवं श्री शिम्भुदेवस्य अष्टोत्तरं शतम्